शुक्रं वरधरं विष्णुं शशिवर्णं चतुर्भुजम् प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये व्यासं वसिष्ठनप्तारं शक्त्यस्तोत्तमकल्मषम् पराशरात्फलं वन्दे शुकदाकं तपोनिधिम् व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वविष्णवे इत्यस्य स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे ॐ नमो विष्णवे, विष्णवे प्रभविष्णवे श्रीवैशम्पाय न उवाच श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवम् पुनरेवाभ्यभाषत युधिष्ठिरं वाच किमेकम् दैवतम् लोके किं वाप्येकम् परायणम् सुवन्तः कङ्कमत्यन्तप्राप्नु वा शुभम् को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तुर्जन्म संसारबन्धनात् श्रीभीष्मो वाच जगत्प्रभुम् देवदेवमनन्तम् पुरुषोत्तमम् स्तुवन्नाम सहस्रेण पुरुषस्तदतोत्थितः तमेव चयन् नित्यम् भक्त्या पुरुषमव्ययम् ध्यायम् स्तुवन् नमस्यम् च यजमानस्तमेव च अनादिनिधनम् विष्णुम् सर्वलोकमहेश्वरम् श्लोकाध्यक्षम् स्तुवन् नित्यम् सर्वदुःखातिको ब्रह्मण्यम् सर्वधर्मज्ञम् लोकानाम् कीर्तिवर्धनम् श्लोकनाथम् महद्भूतम् सर्वभूत भवद्भवम् केष मे सर्वधर्माणाम् धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षम् तवैरत्यैन्न परमम् यो महत्तेजः परमम् यो महत्तपः परमम् यो महद्ब्रह्म परमम् यः पलायणम् पवित्राणाम् पवित्रम् यो मङ्गलानाम् च मङ्गलम् दैवतम् देवतानाम् च भूतानाम् यो मेहत्रिया यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयम् यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रम् मे शृणु पापभयापहम् यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि भक्ष्यामि भूते ऋषिर्नाम्नाम् सहस्रस्य वेदव्यासो महामुनिः छन्दो तथा देवो भगवान् देवकी सुतः अमृताञ्जोद्भवो बीजम् शक्तिर्देवकी नन्दनः कृतामाहृदयम् तस्य शान्त्यर्थे विनियुज्यते विष्णुम् जिष्णुम् महाविष्णुम् प्रभुविष्णुम् महेश्वरम् अनेकरूप दैत्यान्तम् नमामि पुरुषोत्तमम् अस्य श्रीविष्णोर्दिव्यसहस्रनामस्तोत्र महामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुच्छन्दः श्रीमहाविष्णु परमात्मा श्रीमन्नारायणो देवता अमृतांशोद्भवो भानुरिति बीजम् देवकीनन्दनश्रेष्ठेति शक्तिः उद्भवः क्षोभणो देव इति परमो मन्त्रः धर इत्यत्र प्रथङ्गपाणिरक्षोभ्य इति नेत्रम् कृतामरस्वामेति कवचम् आनन्दम् परब्रह्मेति योनिः ऋतुः इति दिग्बन्धः श्रीविश्वरूप इति ध्यानम् श्री महाविष्णु कीर्त्यर्थे जपे विनियोगः जान श्रीयोरङ्गेशे शुचिमणि विरचस्यैकते मौक्तिकाना मालासनस्य स्फटिक मणिनिभैर्मक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरभ्रैरुपरि विरचितैर्मुक्तभीष आनन्दीनः पुणीयादरिणैन गदा गुःपादौ यस्य नाभिर्वीरसुरनिलश्चन्द्र सूर्यौ च नेत्रे कन्नावाचा शिरोद्यौर्मुखमपि दहनो यस्य वार्तेयमब्धिः अन्तस्थम् यस्य विश्वम् सुरनरखगो भोगि गन्धर्वजैत्यैः चित्तम् रं रम्यते तं त्रिभुवन वपुषुम् विष्णुमीशं नमामि ॐ नमो भगवते वासुदेवाय शान्ताकारम् भुजरशयनं शयनम् पद्मनाभम् सुरेशम् विश्वाधारम् गगन सदृशम् मेघवर्णम् शुभाङ्गम् लक्ष्मीकान्तम् कमल नयनम् योगि हृध्यानगम्यम् सन्देविष्टुम् भव सर्वलोकैकनाथम् मेघश्यामं कीतकौशेयवाकम् श्रीवत्साङ्गं कस्तुभोद्भासिताङ्गम् पुण्योपेतम् पुण्डलीकाय दाक्षं विष्णुं वन्दे सर्वलोकैकनाथम् नमस्तमस्तभूतानामादिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभ विष्णवे सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसि रुभेक्षणम् हारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम् छायायां पारिजातस्य हेम सिंहास नोत्तरी पासीनमम्बुदश्याममायताक्षमलङ्कृतं चन्द्राननं चतुर्बाहुं श्रीवत्साङ्कितमक्षम् ऋक्मिणी सत्यभामाभ्यां च हिदं कृष्णमश्रे विश्वं विष्णुं नृत्कारो भूतभव्यभवत्प्रभुः भूतदृग्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययपुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदाम् नेता प्रधानपुरुषेश्वरः नारसिंहवपुश्रीमान् केशवः पुरुषोत्तमः सर्वश्च शिवस्थानुर्भूतादिर्विधिरव्ययः स्वम्भवो भव नो भक्ता प्रभव प्रभुरीश्वरः स्वयम्भूष्यम्बुराजित्य पुष्टराक्षोमः स्वनः अनादिनिध नो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषि केश विश्व कर्मा मनुस्पष्टात्थविष्ठस्थविरोद्ध्रुवः अग्राशै शाश्वत कृष्णो लोहिताक्षप्रदर्दनः प्रभुतस्त्रिक पवित्रम् मङ्गलम् परम् ईशानप्राणरप्राणो ज्येष्ठ श्रेष्ठप्रजापतिः हिरण्यगद्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी मेधावी विक्रमक्रमः अनुत्तमो दुराधर्ष कृतज्ञकृतिरस्मवान् सुरेशः शरणम् शर्म विश्वरेत प्रजा भवः अधः संवत्सरोग्यानप्रत्ययः सर्वदर्शनः अजत् सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः कृशा कपिरमेयात्मा सर्वयोगविःसृतः वसुर्वसुमनास्तमात्मा संविदस्तमः अमोघपुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहु शिराभ्रुर्विश्वयोगिः शुचिश्रवाः अमृत शाश्वतस्थानुर्वरारोहो महातवाः सर्वदसर्वविद्वानुर्विश्वरवित्तमिः लोकाध्यक्षसुराध्यक्षो धर्माध्यक्ष कृता कृतः चतुरात्मा चतुर्व्यूहश्चतुर्दंष्टश्चतुर्भुजः भ्राजिष्णुर्भोजनम् भोक्ता सहिष्णुर्जगदादिजः जिजः अनभो विजयो चेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनप्रांशुरमोघस्तु चिरूर्जितः अतीन्द्रः सङ्ग्रहस्तर्गो धृतात्मा नियमो यमः वेद्यो वैद्यस्तदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर् महावीर्यो महाशक्तिर्मद्युतिः अनितेष्य वपुश्रीमानने आत्मा महादृभृति महेश्वासो मही भक्तः श्रीनिवासस्तसङ्गतिः अनिरुद्धुरानन्दो गोविन्दो गोविदम्पतिः मरिचिद्धमनोऽहंसः सुपर्णो भुजगोत्तमः हिरण्यनाभस्तु गपः पद्मनाभप्रजापतिः अमृत्युः सर्वदृक्सिंहत्सन्धाता सन्धिमान् स्थिरः अयोधुर्मस्ता विश्रुदात्मा सुराविः गुरुगुरुतमो धाम सत्यः सत्यपराक्रमः निमिजो निमिष सग् वाचस्पतिरुदारधीः अग्रणी ग्रामणी श्रीमान् नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षत् सहस्रपात् आवर्तनो निवृत्तात्मा संवृतस्सम्प्रमर्दनः अगस्संवत्तकोगन्धिरहिरो धरणीधरः सुप्रसादप्रसन्नात्मा विश्व विश्वभुक्विभुः तत्कर्ता सत्कृतस्साधु नरः असङ्ख्येयोप्रमेयात्मा विशिष्टशिष्टकृत्युजिः सिद्धार्थ सिद्धसङ्कल्पसिद्धितः सिद्धिधाधनः वृषा हि वृषभो विष्णुर्वृषपर्वा वृषोदरः वध्वनो वर्धमानश्च विविक्तश्रुतिसागरः सुभुजो दुर्धरो वाग्नि महेन्द्रो वसुतो वधुः वासु। नैकरूपो बृहद्रूप शिपिमिष्टप्रकाशनः ओजस्तेजोद्युतिधरप्रकाशात्मा प्रतापणः सिद्धस्पष्टाक्षरो मन्त्रश्चन्द्राम् शुभास्कर द्युतिः अमृतांशुद्भवो भानुश्य बिन्धुः सुरेश्वरः औषधम् जगतत्सेतुः सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदप्रभुः युगादिकृद्युगाभक्तो नैकमायो महाशणः अदृश्योव्यक्तरूपश्च सहस्रजितन्तजित् इष्टो विशिष्टश्चिष्टेन च शिखण्ड्री जघुषो वृषः क्रोधः क्रोधतविश्वबाहुर्महीधरः अच्युतप्रतिथप्राणप्राणदोगासवानुजः अपाम् निधिरधिष्ठानमप्रमत्त प्रतिष्ठितः स्कन्दस्कन्दधरो धुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुराजिदेवः पुरन्दरः अशोकतारणस्तारशूरश् शौरिर्जनेश्वरः अनुकूलश्च तावत्त पद्मीपद्मनिभेक्षणः पद्मनाभोरविन्दाक्षः पद्मगर्भशरीरभृत् महद्भिवृद्धो वृद्धास्सा महाक्षोगरुडध्वजः अरुलश्शरभो भीमत् समयज्ञो हविधरिः सर्वलक्षणलक्षण्यो लक्ष्मीपान्तमितिञ्जयः तिक्षरोहितो मार्गो हे दुर्गामोदरस्थः महीधरो महाभागो वेगवान विदर्शनः उद्भवः क्षोभणो देव श्रीगद्भक्तरणेश्वरः करणम् कारणम् कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानसंस्थानस्थानदो ध्रुवः परधिपरमस्पष्टतुष्ट मार्दो नेयोनयोनयः वीरः शक्तिमताम् श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठ पुरुष प्राणप्राणदप्रणवपतुः हिरण्यगर्भशत्रुघ्नो व्याप्तो वायुरघोक्षयः ऋतुस्तु दर्शनकार परमेष्ठीपरिग्रहः उग्रसंवत्तरो दक्षो विश्रामो विश्वदक्षिणः थावरस्थाणुप्रमाणम् बीजमव्ययम् अथो नो महाकोशो महाभोगो महाधनः अनिर्विन्यर्थविष्ठो भूर्धर्मयूपो महामखः नक्षत्र हेमिर्नक्षत्रे क्षमः क्षामः समीहनः यज्ञ मेज्ञश्च क्रतुः सत्वम् तदङ्गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञोद्यानमुत्तमम् सुव्रतस् सुमुखत् सूक्ष्म सुघोषत्सु खरस्सु हृदि मनोहरोधि रक्रोधो वीरबाहुर्विदारणः स्वापन स्ववशो व्यापीनैतात्मा नैकर्म कृति वक्तलो वक्तलो वक्त्री रक्तभोधनेश्वरः धर्म कुब्धर्मीक्षरमक्षरम् अभिज्ञाता सहस्रांशुर्विधाता कृतलक्षणः प्रभस्तिरे निस्तत्सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः पुत्रो गोपतिर्गोप्ताज्ञानः सोमपो मृगतः सोमः दत्तमः विनयो जयः सत्यसन्धो दासाघस्तात्पदम्पतिः जीवो विनयि दासाक्षी मुन्दो निरविक्रमः अम्भो निधिरनन्तात्मा महोदधिशयोऽन्तकः अजो महार्घस्वाभाव्यो जिरामित्र मित्रप्रमोदनः आनन्दो नन्दनो नन्द त्रिविक्रमः महर्षि कपिराचार्य कृतज्ञो मेदिनीपतिः त्रिवरत्रि दशाध्यक्षो महाशृङ्गकृतान्तकृते महावराहो गोविन्द सुषेणः कनकङ्गी दुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः मेधा स्वाङ्गो जिदकृष्णो दृढसङ्कर्षणोच्युतः वरुणो वारुणो वृक्षपुष्कराक्षो महामनोः भगवान् बरहानन्दी वरमाली हलायुधः आदित्यो ज्योतिरादित्यसहिष्णुगतिसप्तमः गृहन्वाखण्ड परशुद्धारुणो द्रविणप्रदः दिवस्पृक् सर्वदृत्यासो वाचस्पतिरयो निजः कृतामद्राम वा निर्वाणम् भेषयम् बृहत् सन्न्यासवृक्षमशान्तो निष्ठा जान्तिः परायणम् शुभाङ्गशान्ति दक्षिष्ठा कुमुदकुवलेशयः गोहितो गोपदे गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ती निवृत्तात्मा संक्षेपताक्षेम कृत् शिवः श्रीवत्सवक्षा श्रीवास श्रीपति श्रीमताम्बरः श्रीर श्री श्रीनिवास श्रीनिधि श्रीनिभावनः श्रीधर श्रीकर श्रेयः श्रीमाल्लोकत्रयाश्रयः स्वक्षस्वङ्गश्चकानन्दो नन्दि ज्योतिर्गणेश्वरः विजिदात्मा विधेयात्मा तत्कीर्तिच्छिन्न संशयः पुरीर्णः सर्वतश्चक्षुरनीश्वतः स्थिरः भूषयो भूषणो भूतिर्विशोकच्छोकनाशनः अच्युष्मानच्चित् कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथ प्रत्युम्नोपितविक्रमः कालनेमिनिभावीरशौरिशूरजनेश्वरः त्रिलोकात्मा त्रिलोकेश केशवक्केशिहा हरिः कामदेवः कामपालः कामी कान्तकृतागमः अनिर्देश्य वपुर्विष्णुर्वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्म नृद्ब्रह्म ब्रह्म ब्रह्म निवधनः ब्रह्म ब्रह्मी ब्रह्मज्ञो ब्राह्मण महाकमो महाकर्म महातेजामहोरगः महाकतुम् महायज्ञो महाहविः संयत्तव प्रियस्तोत्रम् स्तुतिस्तोतारणप्रियः पूर्णः पूरयिता पुण्यः पुण्यकीर्तिरणामयः मनोजवस्तीथगरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुवसुमनाहविः सज्जतिस्तत्कृतिस्सत्ता सद्भूतिस्तत्परायणः शूरतेनो यदुश्रेष्ठः सन्निवासः सुयामुनः भूतावासो वासो वासुदेवः सर्वासुनिलयो नलः दत्पहा दत्पदो धृत्वा दुद्धरोथा पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तशतमूर्तिश्शदाननः एव नैकस्थवर्त किम् यत्तत्पदमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चङ्गनाङ्गली वीरः वृषभः शून्यो घृता क्षीरजलश्चरः अमाने मानदो मान्यो लोक स्वामी त्रिलोकधृति सुमेधा मेधयो धन्य सत्यमेधाधराधरः तेनो वृषोऽभ्युतिधरः सर्वशत्रभृतां वरः प्रग्रहो निग्रहो व्यग्रो नैक शृङ्गो गराग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेद विवेकपात् समावत्तो निवृत्तात्मा दुर्जयो दुरविक्रमः दुल्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभाङ्गो लोकतारङ्गतं सुष्टम् सुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रक्तनाभः सुलोचनः अर्पो वाजसनः शृङ्गी जयन्तः सर्व सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः महाह्रदो महागर्तो महाभूतो महानिधिः कुमुदकुन्दर कुन्द्र पद्यन्यपावनो नियः अमृताजोऽमृतवपुः सर्वज्ञः सर्वतोमुखः सुलभस्सु मृगसिद्ध्यः शत्रुजिच्छत्रुतापनः यग्रोधो दुम् वरोश्च त्यक्ष्णूरान्ध्रैषूदनः सहस्राश्चित् सप्त ऋ सप्तैः सप्तवाहनः अमूर्तिरन् भोचिन्त्यो भय हृद्भयनाशनः अनुबृहत् महान् अजदत्स्वधस्वास्य प्राग्वं शोभंशवर्धनः भारभिक्कथितो योगी योगीश सर्वकामदः आश्रमश्रवणः क्षामः सुपर्नो वायुवाहनः धनुर्धरो धनु धनुर्वेदो दण्डो दनयितादमः अपराजित सर्वसहो नियन्त्राणि यमो यमः सत्त्ववान्तात्विकस्तधर्मपरायणः अभिप्रायप्रियाहोहप्रियकृत्रितिवर्धनः विहाय स ग्योतिसुहतिकुतुः विभुः कविर्विलोचनः सूर्यक्रविदारविलोचनः अनन्तोऽभूत बुद्धोक्ता सुखदो नैकजोग्रजः अनिर्विन्नः सदामर्षी लोकाधिष्ठानमद्भुतः सनात्सनातनतमः कपिलः कपिरं स्वस्ति दः स्वस्ति कृत् स्वस्ति स्वस्ति दक्षिणः अरोग्रः कुण्डली चक्री विक्रम यूर्जितशासनः शब्दातिकः शब्दसः शिशिरः शर्वरीकरः अक्रूरपेश दक्षो दक्षिणः क्षमिणां विद्रोत्तमो वीतभयः पुण्यश्रवणकीर्तनः श्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्रनाशनः वीरः रक्षः सन्तो जीवनपर्यवस्थितः अनन्तरूपोऽनन्तश्रीजितमन्युर्भयापहः चतुरश्रो गभीरात्मा गिरिजोऽव्यादिजो द्विजः अनाधिर्भूर्भुवो लक्ष्मी सुवीरो रुचिरङ्गरः जननो जन, जन जन्मादिर्भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पहासप्रजागरः ऊर्ध्वरस्तथाचार प्राणरप्रणवप्रणः प्रमाणम् प्राणनिलय प्राणभृत्राप्राणजीवनः सत्त्वम् तत्त्वविदेकात्मा जन्ममुत्युजरातिगः मृत्युजरातिगः भूर्भुवस्वस्थरुस्तार सविताप्रवितामहः यज्ञो यज्ञपदिर्यज्ञाङ्गोयज्ञवाहनः यज्ञवृद्यज्ञकृत्यज्ञी यज्ञभुक्त्यज्ञसाधनः यज्ञभुत्यज्ञसाधनः यज्ञान्तकृत्यज्ञादेव च आत्मयो निःस्वयम् जातो वैखानसामगायनः देवकीनन्दन स्रष्टाक्षितीश पापनाशनः शङ्ख बृन्दकी चक्रीशाङ्गधन्वा थाङ्गपाणि रक्षोभ्यः सर्वप्रहरणायुधः सर्वप्रहरणायुधों नमयति परमाली गरीशाङ्गी शङ्खी चक्री च नन्दकी श्रीमान् नारायणो विष्णुर्वासुदेवोऽभिरक्षतुमाली गरीशाङ्गी शङ्खी चक्री च नन्दकी श्रीमान् नारायणो विष्णुर्वासुदेवोऽभिरक्षतु ी गरीशाङ्गी शङ्खी चक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु इदम् कीर्तये यस्य केशवस्य महात्मनः नाम्नाम् सहस्रम् दिव्यानामशेषेण प्रकीर्तितम् य इदम् श्रुणुयान् नित्यम् यश्चापि परिकीर्तये नाशुभम् प्राप्नुयास् किञ्चित् सोमुत्रेह च मानवः वेदान्त ब्राह्मणस्य क्षत्रियो विजयी भवेत् वैश्वा क्षुद्र वृद्धस्य सुखमवाप्नुयात् धर्मार्थी प्राप्नुयात् धर्ममर्थार्थी चाख्यमाप्नुयात् कामानवाप्नुयात् कामी प्रजासी चा प्रिया प्रिया भक्तिमान्यः स दोत्थाय सहस्रम् वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् यश प्राप्नोति विपुलम् याति प्राधान्यमेव च अचलाम् श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तमम् न भयम् क्वराप्नोति वीर्यम् तेजश्च विन्दति भवस्य रोगोद्युतिमान् भररूपगुणान्वितः रोगात्तो मुच्यते रोगाद्बद्धो मुच्येत बन्धनात् भयान्मुच्चेत भीतस्तु मुच्चेतापन्न आपणः दुर्गान्यतितरस्याशु पुरुष पुरुषोत्तमम् सुवन्नाम सहस्रेण नित्यम् भक्तिसमन्वितः वासुदेवाश्र यो मत्यो वासुदेवपरायणः सर्वपापविशुद्धात्पायातिर्ब्रह्मसनातनम् न वासुदेव भक्तानामशुभम् विद्यते क्वचित् जन्म मृत्युजराव्याधिभयम् नैवोपजायते इवं तवमधीयानः श्रद्धा भक्तिसमन्वितः युज्येतात्मसुख क्षान्ति श्रीधृतिस्मृतिकीर्तिभिः न क्रोधो न च न लोभो न शुभा मतिः भवन्ति कृतभुण्यानाम् भक्तानाम् पुरुषोत्तमे द्यौतचन्द्रात्तनक्षत्राखं दिशो भूर्महोदधिः वासुदेवस्य वीर्येण विधृतानि महात्मनः ससुरासुरगन्धर्वम् सयक्षोरगराक्षसम् जगत्पशेवत्ततेजम् कृष्णस्य सचराचरम् इन्द्रियाणि बुद्धिः सत्त्वम् तेजोबलम् धृतिः वासुदेवात्मकान्याहुः क्षेत्रम् क्षेत्रज्ञ एव च सर्वागमानामाचार प्रथमम् परिकल्पते आचारप्रभवो धर्मो धर्मस्य प्रभुरच्युतः ऋषयपितरो देवा महाभूतानि धातवः जङ्गमा जङ्गमम् चेदम् जयन्नारायणोद्भवम् योगो ज्ञानम् तथा साङ्ख्यम् विद्या शिल्पादिकर्म च वेदाशास्त्राणि विज्ञानमेतत् सर्वम् जनाद् एको विष्णुम् वदद्भूतम् स्त्रीलोकान् व्याप्य भूतात्मा विश्वभुवम् व्ययः इमं स्तवम् भगवतो विष्णो व्यासेन कीर्तितम् पदेच्छेत् पुरुष श्रेयत् प्राप्तुं सुखानि च विश्वेश्वरमयं देवं जगत प्रभुवव्ययम् भजन्ति ये पुष्कराक्षं लते यान्ति पराभवम् लते यान्ति पराभवम् उन्नमयिति अर्जुनोवाच स्वपत्रमिशालाक्ष पद्मनाभसुरोत्तम भक्तानामनुरक्तानाम् त्राता भवजनार्जन श्रीभगवानुवाच माम् नाम सहस्रेण स्तोतुमिच्छति पाण्डवा सोऽहमेकेन श्लोकेन स्तुत एव न संशयः स्तुत एव न संशयोन्नम इति वासुदेवस्य वासिदम् भुवनत्रयम् सर्वभूतनिवासोऽ वासुदेव नमोस्तु ते वासुदेव नमोस्तुतो पार्वत्युवाच केनोपायेन लघुना विष्णोर्नामसहस्रकम् पठ्यते पण्डितैर्नित्यम् श्रोतुमिच्छाम्यहम् प्रभो ईश्वरो वाच श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम चतुल्यं राम नाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम चतुल्यं रामनाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम चतुल्यं रामनाम वरानने नमो नमः इति ब्रह्मोवाच नमोत्रय सहस्रमूर्तये सहस्रपादाक्षि शिरोः सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः सहस्रकोटियुगधारिणे नमोन्नम इति सञ्जय उवाच यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयो भूतिर्ध्रुवानी निर्मतिं मम श्रीभगवानुवाच अनन्याश्चिन्तयन्तो मा ये जना पयुपासते तेषाम् नित्याभियुक्तानां योगक्षेमम् अहम्यहम् परित्राणाय राधूनाम् विनाशाय च दुष्कृताम् धर्म संस्थापनार्थाय सम्भवामि युगे युगे आर्ताभिषण्णा शिथिलाश्च भीता घोरेषु च व्याधिषु वर्तमाना संकीर्त्य नारायण शब्दमात्रं विमुक्त सुखिनो भवन्तु कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलम् परस्मै नारायणायति समर्पयामि